मेन वीडियो ओम तत्सर्वम् ओम तत्पुरोर्नमः अंशश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं षट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः वन्ददा भागो ज्योतिरसोऽमृतं ब्रह्मभूर्भवस्वरोम् अधैदं विष्णवे तरुन्निर्भवति यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठति स्तोत्र जुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णवक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदोक्त दिव्य सुवर्ण मंत्रपुष्पांजलिं समर्पयामि मनसे आत्म प्रदक्षिणं मनसुलो प्रदक्षिण చేసుకోండి కుదిరితే లేదా చేయండి यानि कानि च पापानि जन्मान्तरकृतानि च कानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवा त्राहि मां कृपया देवी शरणागतवत्सली చెప్పండి అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష శ్రీ వారాహి దేవ్యై నమో నమః శ్రీ నాగదేవతాయై నమో నమః विश्वकालिनी माता की जय। चरण श्री नागदेवता रेणुका इल्लम्म माता की जय। साधयामि छामराभ्यां वीरयामि नृत्यं निर्वयामि गीतं श्रावयामि आनन्दगानारोहयामि पुष्पानारोहयामि गजानारोहयामि नमस्कारागोपचार देवोपचार भक्तिपचार शक्तिपचार मंत्रोपचार शिवोपचार वेदां समारोहयामि मंत्रजपनि मंत्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं तदस्तुते श्री वाराही नवरात्रि नारायण पूजाख्यं समर्पयामि।